पथे अतियधर्योर् आद्युमत्वे भाते प्र तुमज्जनेषु यच्छीदयच्छ वसत् प्रजातदस्मासु द्रविणम् धेहि चित्रं ब्रह्म जज्ञानं प्रथमं पुरस्तात् विषे मतस्तु ऋतो येन आवह बु स््न्या उपमा अस्य भिष्ठ सतश्च योनि न शतश्च विवह इन्द्रं वो विश्वतस्त्वरि हवामहे जनेभ्यः अस्मत्मस्तु केवलः अस्मत्मस्तु केवलः ॐ शुक्त्रन्ते अन्यत्य च तन्ते अन्यद्विषुरूपे अह नीत्यौरिवासि विश् ॐ विष्णुवीर्म नमः माय वसि स्वभावो भद्रते ते पूजन्मेह धातिरस्तु इन्द्राणी हासु पत्ने महामाश्रमो न ह्यस्या अपरञ्चन जरस्थामगते पतिः इन्द्रमरुत्व इह पाहि सोमं यथा साते अपि तव प्रणीते तव शुभशर्मन् व कवय सूर्य ओग्निग्निभिस्तरक्ष नपतु सूर्य सिंह तो वातरापथ यमा सोम गु सुत यमा चुहुता हवि यमगुह्म यज्ञो गच्छत्यग्नि दोषो अरङ्कृतः प्रजापथेनेतान्यो विश्वाद्भातानि पहृता बभूव या मास्ते अस्तु वयगुष्याम मा प्रतयोर ईणाम् ओम कया नश्चित्र अभवत् रूते सदा प्रथस्तका कया सतेष्ठयावृतायंगौ प्रतिरक्रमे दशनं भास हंपुनः वेतनौ च प्रयन्तुवः नमो अस्तु सर्वे यो ये केच थेवी मनो ये अंतरिक्षे ये ये देवी दिवेभ्य सर्पेभ्यो नम ओतुंकृण्वन्तभेषो मरियासे सोष्धेरजाथह चित्रचित्रं चितयन्तमस्मे चित्रक्षत्रचित्रतमं वश्रोभन् चन्द्रं रयिं पुरुवीरौ बृहन्तौ चन्द्रचन्द्रभिर्गृह्णते युवस्व ब्रह्मसेवानां पदवि कीनां रुषेर्विप्राणाम् महेश भृगाणां येन वृत्राणागु स्वधे तिर्वनागु सोमः तोमा रे भन्नो रे भन्नो यजामहे गम यजाहेशुन्धि कोष्ठिवर्धनमकन्धना मृत्युर्मुक्षीयृताो अनो यो असुयोचीषु यो ऋत्रो विस् भुवन विवेश तस्म्रय नमो अस्तु ये ए सहस्र मयुत्पम पासा मृत्युो मर्तया यहन्तवे तान आयया सर्वान वयजामहे मृत्युभे स्वाहा मृत्युभे स्वाहा प्राणानं ग्रंथि रसिरुद्रो मावेशांतकः तेनाप्यायस्व नमो रुद्रा विष्णुवे मृत्युर्मे पाहि यजमान सर्वापम यजमा सर्वाप मृत्यु नश्य तो आयुर्वर्धता दीर्घमायु यजमा श्रीमंत सर्वोत्रुभ्यनामेभ्यनाम धेयत्या क्षेम स्थर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्ध्यर्थ धर्म अर्थ काम्य मोक्ष चतुर्वध फल पुषाथिथ्य संपूर्ण शरीर आरोग्यता फल सिद्ध्यर्थो शिरह संबंधित बाधा निवृत्त्यर्थो कंठ संबंधित बाधा निवृत्त्यर्थो उदर संबंधित बाधा निवृत्त्यर्थो जन्म लग्न अवश्यत नाम लग्ना वशातु गोचर लग्ना वशातु जन्म नक्षत्र वशातु नाम नक्षत्र वशातु ये ये ग्रहः अरिष्ट स्थानेषु स्थिताह तैहि स्तैहि वर्तमान वर्तिष्यमान सूचित भावित आगमी दृष्ट अरिष्ट दोष परिहारार्थम सर्व ग्रह दोष निवारणार्थम श्री आदित्य ग्रहव ग्रहणां मध्ये अधिदेवता प्रत्यच देवता सहिता सर्व ग्रह मूल मंत्र जपान करिष्यामहे सूर्य ग्रहः ओम आ कृष्णे न रजसा वर्तमानो मत्यं च हिरन्य स वितारथेन देवो या भुवन निपश्यन् अग्न्यौ विश्ववेदसम् अस्य यज्ञस्य सुह्रतु कदृद्राय प्रचेतसे निरुष्टमाय तव्यसे रोचे मासन्तमगुहृते ॐ आकृष्णे नरजसावर्तमानो निशयन्नमृतं मत्यं च हिरण्ययेन स प्रेता रथेन देवोया ते भुवना निपश्यन् ॐ आकृष्णे नरजस्थावर्तमानो निवेशयन् नमृतं मत्यं च हिरण्ययेन स रथेन ो या ते भुवन निपश्यन् ॐ कृष्णे नरजसा वर्तमानो निेषयन् न मृतं मत्यं च रथेन एवो या भुवन निपश्यन् ॐ कृष्णे नरजसा वर्तमानो निहेषयन्न मृतं मत्यं च हे संज्ञयेन स पीता रथेन देवो या भुवना निपश्यन् ॐ कृष्णे वर्तमानो निभेषयन् अमृतं मद्यं च हिरण्ययेन सफेतारथेन देवो या ते भुवन निपश्यन् ॐ आकृष्णे नरज नरजसावतमानो निभेषयन् अमृतं मत्यं च रण्ययन सफेदारे वोया ते भुवना पश्यन् निपश्यन् ॐ आ कृष्णे नरजस्रावर्तमानो निवेशयन् अमृतं मत्यं च हिरण्ययेन स भीतारथेन देवो या ते भुवनात् ॐ ओम कृष्णे नारद सवर्तमानोनि भेषयन् नम्रतम् मत्यौच हिरण्येन स भीतारथेन विवो याति भुवन निपश्यन् ओम कृष्णे नारद सा ओम नमः कृष्णे नरजसा रजसा वर्तमानो निधे चयन्न मृतं मत्यं च हिरण्ययेन सभेता सवितारथेन एव ते भुवन निपश्यन् अ कृष्ण नरजसवत्मानो निमेशयन् अमृतम मत्यम च ये वोयाते भुवना ओम ओमा कृष्ण नरजसवत्मानो निभेशयन् अमृतं मत्यं च हिरण्ययेन सवेतारथेन वितारथेन देवोया ते भुवनं ॐ आ कृष्णे नरजस्रावर्तमानो निभेषयन् अमृतं मत्यं च

देवोयते भुवना निपश्यन् ॐ मा कृष्णे न रजसा वर्तमानो निेषयन्नमृतं मत्यु च हिरण्ययेन स वेतारथेन देवोयते भुवना निपश्यन् ॐ आ कृष्णे न रजसा वर्तमानो निेषयन् नमृतं मत्यमुच हिरण्ययेन स प्रीतारथेन देवो य भुवना निपश्यन्नो अग्निं सूतं व्रोणी होतारं अस्य यज्ञस्य चोक्रतु तद्दुत्रय प्रजेतसे विधुष्टमया सव्यसे ओके मा, मा जंतमगु हृजे यजमानानाम श्रीमंतः सर्वेषां सर्वगोत्रभ्यः सर्वनामधेयेभ्यः सर्वधेवत्या क्षेम स्थर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्धि अस्तु धर्म अर्थ चतुर्विध फल पुषाथ सिद्धि अस्तु संपूर्ण शरीर आरोग्यता फल सिद्धि अस्तु शि संबंधित बाधा निवृत्ति अस्तु कंठ संबंधित बाधा निवृत्ति अस्तु उदर संबंधितवृत्ति अस्त सूर्यग्रहदोषरिहार अस्तु सूर्यग्रह अग्रह फल प्रसाद सिद्धि अस्तु इतगाम्या फल सिधिः अस्तु चन्द्रग्रहः ॐ आप्यायस्व समे तु ते विश्वतस्तोम सङ्गते अप्सुभे सोम अब्रवीतन्तर्विश्वानिभे भेषज अग्निं च विश्वं शंभुवा मापस्य विश्वभेषदि गौरी मे ओम विष्णुवे नमः गौरी मे मायरावद नु अनुगाथा जब जबाबोतोनाव ओम विष्णुवे नमः गौरी मे माया विला ने तट्ठ एकवदि द्वीपदी सा चतुष्पदि अष्टपदि नवपदि बप అన్నీ చూసే చేస్తున్నాం చూడకుండా అన్నీ అపస్వరాలు వస్తున్నాయి అందువల్ల అన్నీ కూడా ఈ యొక్క వారం రోజుల నుంచో ఎప్పటి నుంచో చూసే అన్ని మంత్రాన్ని మొత్తం అంతా కూడా చూసే చదువుతున్నాము ఆ విధంగా చూసే అంతా చేస్తూ జరుగుతూ జపం చేయటం చూస్తూ చేస్తూ జరుగుతుంది ఓం విష్ణు ఓం పదకొండు పదకొండు సార్లు అయినా కనీసం అందరి కోసం చేయు అని సాగి ఆంజనేయ శాస్త్రి గారు బ్రహ్మశ్రీ దొండమిత్రులు సుబ్రహ్మణ్య శర్మ గారు ఇద్దరు కూడా అందరి కోసం చేయు నాయన ఒక్కసారైనా కూడా కొంతకాలం అయినా చేయి బాబు నువ్వు మర్చిపోకుండా ఉంటావు నువ్వు అందరికి చేసినట్టుగా ఉంటుంది రెండు లాభాలు ఉంటాయి అని ఆ గురువు గారు అట్లా చెప్పారు अनुग्रह जपालविषय ॐ विष्णवे ओम नमः ओम् आप्ययस्व समे तु ते विश्वतस्तोम वृष्णीयं भावदस्य सङ्गचे ॐ आप्य यस्व समे तु ते विश्वतस्तोम वृष्णीयं भावदस्य सङ्गचे ॐ आप्याय स्व समे तुते विश्वतस्तोम कृष्णेयं भावदस्य सङ्गते ॐ आप्याय स्व समे तुते विश्वतस्तोम कृष्णीयं भावदस्य सङ्गते ॐ आप्यायस्व सम विस्वतोमो भजस् संगठे ओं आप्याय स्वे विस्वत सोमृष्णीयों भाव से

पृष्णीय फवाद से संगते ओं आप्यायस्वेकुते विस्वस्तोम पृष्णीय फवाद से संगते ओं आप्यायस्वेकुते विस्वस्तोम वृष्णीय फवाद संगते ओम आप्याय स्वेतुते विश्वस्तोम वृष्णे भावज संगथे ओम आप्याय स्वेतुते विश्वस्तोम वृष्णे भावज संगथे ओम आप्याय स्वसमे तुते विश्वतस्तोम ऋष्णीयं भभावजस्य संगछे ओम आप्याय स्वसमे तुते विश्वतस्तोम ऋष्णीयं भभावजस्य संगछे पणिनो साहब ओम ॐ आप्यायस्व समे तु ते विश्वतः सोम वृष्णेयुं भवाजस्य सङ्गते अप्सु मे सोमो अब्रवीतन्तर्विश्वानिभेषज अग्न्युं च विश्वशम्भुव मापश्च विश्व भेषजीः भूरि मेमाय सलीला क्षत्येकपदी द्विपति सा चतुष्पदी अष्टपथी नवपदि बभूषे सहस्राक्षर परमे व्योमन् यजमानानाम् श्रीमन्तः सर्वेषां सर्वगोत्रुभ्यः सर्वनामध्येयेभ्यः सर्वनामधेयवत्याः हेम स्थैर्य विजय अभय आयु आरोग्य ऐश्वर्य अभिवृद्धि अस्तु धर्म अर्थ काम्य मोक्ष चतुर्विध पुरुषार्थ सिद्धि संपूर्ण शरीर आरोग्यता फल सिद्धि अस्तु सिरह संबंधित बाधा निवृत्तिः अस्तु कंठः संबंधित बाधा निवृत्तिः अस्तु उदरः संबंधित बाधा निवृत्तिः अस्तु चंद्रग्रह दोष परिहारः अस्तु चंद्रग्रह अनुग्रहः भव प्रसादः सिद्धिः अस्तु इष्टामम्य सिद्धिः अस्तु